महे तन्नो रुद्रः प्रचोदयात् महादेव्यै च विद्महे रुद्रपत्नी च धीमहि तन्नो गौरीः प्रचोदयात् श्री वल्ली देवतेनाथमेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमो नमः वेदोक्तदिव्यसवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि मनसा आत्मप्रदक्षिणनमस्कारं करिष्ये यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि वर्णश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहिमान् कर्व्यादेवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारणभावेन रक्ष रक्ष सुब्रह्मण्येश्वर स्वामिने नमो नमः आत्मप्रदक्षिणनमस्कारान् समर्पयामि पुनः पूजाख्यं कर्म करिष्ये चन्द्रमाच्छादयामि चावराभ्यां विजयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलकान्नारोहयामि अश्वान्नारोहयामि गजान्नारोहयामि मूषिकान्नारोहयामि शिखडान्नारोहयामि समस्तराजोपचार भक्तोपचार शिक्तोपचार शास्त्रोपचार सर्वोपचार पूजान् समर्पयामि नमः श्री वल्ली देवसेनाथमेत